उपरि राजा अस्ति। राजा शृणोति, राजा शृणोति। विशेषकरवचनं वा उत्तमकरवचनं वा राजा चिन्तयति, वदति। सेवकः करवचनव्यापारी मार्गे अस्ति, आनयतु। व्यापारी आनयतु। सेवकः गच्छति, व्यापारी आनयतु, व्यापारी आनयतु। राजा पृच्छति, करवचनं विशेषकरवचनं मूल्यं किम्? मूल्यं किम्? व्यापारी वदति, एककरवचनं सहस्रम् एव। एककरवचनं सहस्रम् एव। राजा बहु भयमागच्छति। एककरवचनं एकसहस्रं वा इति पृच्छति। तदा व्यापारी वदति, एतत् साधारणकरवचनं नास्ति, एतत् विशेषकरवचनम् अस्ति। व्यापारी वदति। राजा मनसि किञ्चित् कष्टमस्ति, सहस्ररूप्यकाणि ददातु। सहस्ररूप्यकाणि ददातु। राजा वदति, एतत् करवचनं भग्नं भवति, भवतः शिरश्छेदं करोमि। राजा किं वदति? करवचनं भग्नं भवति, भवतः शिरश्छेदनं करोमि। व्यापारी अस्तु महाराज वदति, शीघ्रं गच्छति। व्यापारी शीघ्रं गच्छति। राजा करवचनं मन्दं स्वीकरोति। सहस्ररूप्यकाणि पूर्वतनकालम्, इदानीं सहस्रं चिन्ता नास्ति, पूर्वं बहु मूल्यं। मन्दं स्वीकरोति, पूजाप्रकोष्ठं गच्छति। पूजाप्रकोष्ठं गच्छति। पूजां करोति, पूजां करोति, मन्दं स्वीकरोति, आसन्दे उपविशति। आसन्दे उपविशति, एवमेवं करोति, करवचनं महाराजस्य बहु कोपः। सा तत्र गच्छति, तत्र गच्छति, तत्र गच्छति, वदति, सेवकः व्यापारी अस्ति वा? पश्यतु, आनयतु। व्यापारी अस्ति वा? नास्ति, व्यापारी नास्ति। एकदिनं राजा शृणोति। किं शृणोति? उत्तमकरवचनं शृणोति। महाराजस्य किं सन्तोषं वा दुःखं वा? सन्तोषमस्ति। वदति, सेवकः व्यापारी अस्ति, आनयतु। सेवकः गच्छति, व्यापारी आनयतु। इदानीं राजा वदति, भवतः शिरश्छेदनं करोमि, भवतः शिरश्छेदनं करोमि। इदानीं व्यापारी मनसि बहु भयमस्ति, पृच्छति, महाराज किमर्थं करोति? महाराज किमर्थं, किं कारणं पृच्छति। तदा राजा वदति, भवतः सहस्ररूप्यकरवचनं भग्नं, सहस्ररूप्यकरवचनं भग्नं। सेवकः पृच्छति, राजा भवान् कथम् उपयोगं कृतवान्? कथम् उपयोगं कृतवान् वदतु। राजा वदति, मन्दं स्वीकृतवान्, पूजाप्रकोष्ठं गतवान्, पुष्पं पूजां कृतवान्, एवं कृतवान्, करवचनं भग्नम्। इदानीं व्यापारी वदति, महाराज तद् भवतः दोषः, मम नास्ति, भवतः दोषः, मम नास्ति। राजा पृच्छति, कथं मम दोषः? राजा पृच्छति। तदा व्यापारी वदति, पश्यतु पश्यतु, एतत् सहस्ररूप्यकरवचनं, विशेषकरवचनं, उत्तमकरवचनं, उपयोगं, भवतः दोषः वदति। उत्तमम्।